Hare Krishna. My name is Nandanandan and today I am going to recite 19 to 36 slokas of the 108 important slokas of Bhagavad Gita. 2.63 क्रोधात् भवति सम्मोहा सम्मोहात् स्मृतिविभ्रमाः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति 2.64 रागद्वेषविमुक्तैस्तु विषयानिन्द्रियैश्चरान् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति 2.69 यानि सा सर्वभूतानां तस्यं जाग्रति संयमी यस्यं जाग्रति भूतानि सा निशा पश्यतो मुनयः 3.9 यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर 3.14 अन्नात् भवन्ति भूतानि पर्जन्यादन्न सम्भवः यज्ञात् भवति पार्जन्यो यज्ञकर्म समुद्भवः 3.21 यद्यद् आचरति श्रेष्ठाः तत्तद् एवेतरो जनाः स यत् प्रमाणं कुरुते लोकस्तदनुवर्तते 3.27 प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्काराविमूढात्मा कर्ताहमिति मन्यते 3.37 श्रीभगवानुवाच काम एषा क्रोध एषा रजोगुणसमुद्भवः महाशनो महापाप्मा विद्येनमिह वैरिणम् 4.1 श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययम् विवस्वान्मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत् 4.2 एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकाले नेह महता योगो नष्टा परन्तप 4.3 स एवं मया तेद्या योगा प्रोक्ता पुरातनः भक्तोऽसि मे सखा चेति रहस्यमेतदुत्तमम् 4.6 अजोऽपि सन् अव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया 4.7 यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् 4.8 परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे 4.9 जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन 4.10 वीतरागभया क्रोधा मन्मया मामुपाश्रितः बहवो ज्ञानतपसा पुतमद्भावमागतः 4.11 ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्त्मनुवर्तन्ते मनुष्यः पार्थ सर्वशः 4.13 चतुर्वर्ण्यं मया सृष्टं गुणकर्म विभागसः तस्य कर्तारमपि मां विद्याकर्तारमव्ययम् हरे कृष्ण।